मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहु राजन्यः कृतः ऊरुतरसद्विष्यः त्र्यापुंशोद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुः प्राणसमुख अग्निरजायत नाभ्या आसीदन्तरिक्षं शेष्णोतिं अग्रवयन्नरूपेण वसन्तोष्यासीदाज्यं रेख्म शरधविः सप्तास्यासं सप्तसमिदः कृताः देवाज्ञं दन्वान अवग्नन्मुरुगं वशं यज्ञेन यज्ञमयजन्त देव स्थानि धर्माणि प्रथमान्यासन्न सजन्न यत्र पूर्वे साध्या सन्ति।